शत्रुबुद्धिविनाशाय दीपज्योति नमोस्तु ते दिव्या दिव्यारे दीपत्कार कानी कुण्डलमोतिहार दिव्याहुन् नमस्कार तिळाचे तेल कापसाची वा दिवा तेवे देवा पाशी। उजेड़ पड़े विष्णु पाशी, माझा नमस्कार देवतान पाशी, लक्ष्मी बैस ग बाजे, माझ घर तुला साजे इडा पिडा बाहेर जाऊ दे लक्ष्मी घरात येऊ दे घरचा सर्वाना उदंड आयुष्य सुखसमाधान स्तोत्र लाभुदे गणेशाय श्री श्रीगणेशायनमः भीमरूपी महारुद्रा वज्रहनुमानमारुती वनारी अंजनी सूता रामदूता प्रभञ्जना महाबली प्राणदाता सकला उठवी बळे सौख्यकारी दुःखहारी दूतवैष्णवगायका दीनाथा हरिरूपा सुन्दरा जगदान्तरा पातालदेवता हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे उचली बाहो आवेशे लोटला पुढे, काळाग्नि कालरुद्राग्नि देखता कापति भये ब्रह्माण्डे माईली नेणो आवळे दन्तपङ्गति नेत्राग्नि चालिल्या ज्वाला भ्रुकुटी ताठिल्या बळे पुच्छते मुरडिले माथा किरीटी कुण्डले बरी सुवर्णकटिका सोटी घण्टा नागरा ठकारे पर्वता ऐसा नेटका सडपतडु पाहता मोठे महाविद्युल्लते परी कोटिचा कोटि उड्डाणे झेपावे उत्तरे कडे मन्द्राद्रिसारिखा द्रोणु क्रोधे उत्पाटिला बळे मागुती नेला आला गेला मनोगति मनासी टाकिले मागे तुळणा नसे अनुपासोनि ब्रह्माण्डाये वढा होत जातसे तयासी तुळणा कोठे मंदार धाकुटे ब्रह्माण्डा भोवते वेढे वज्रपुच्छे कु तयासि कैची ब्रह्माण्डी पाहता नसे देखिले डोळा ग्रासिले सूर्यमण्डला वाढता वाढता वाढे भेदिले शून्यमण्डला धनधान्य पुत्र पुत्र पावती पशुवृद्धिपुत्रपौत्रसमस्त स्तोत्रपाठे करूनिया समस्तहि नासति तूटति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा श्लोकी लाभली शोभली बरी दृढदेहो निसन्देहो चन्द्रकला गुणे रामदासी अग्रगण्यो कपिकुलासि मण्डनू रामरूपी अन्तरात्मा दर्शने दोषना सती इति श्रीरामदासकृतसङ्कटनिरसनं श्रीमारुतीस्तोत्रं सम्पूर्णम् श्रीगणपतिस्तोत्र प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यं मायुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् गतिं षड्भिर्मासं षड्भिर्मासफलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यात्समर्पयेत् तत् स विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनिरसननामगणेशस्तोत्रं सम्पूर्णम् श्रीसीतारामचन्द्रार्पणमस्तु गणाधीशजो ईश सर्वागुणान्स मुळारम्भ तो निर्गुणांसा नमो शारदा मूलचत्वार वाचा गमुपन्थ आनन्तयाराघवाचा मना सज्जना श्री चि पाविजे तो स्वभावे, जनी निन्दते सर्व सोडु जनी वन्द्यते सर्वभावे करावे प्रभाते मनी रामचिन्ति उढे पुढे वैखरी राम वदा सदाचारहा थोरसाण्डो नयेतो, जनितो चितो होतो, मना वासना दुष्ट नये रे मना सर्वथा पापबुद्धि न कोरे, मना धर्मता नीति सोडू नको मना अंतरी सार विचार राहो, मना पाप संकल्प सोडू निद्यावा मना सत्य संकल्प जीवी धरावा मना कल्पनाते नको विषया विकारे घडे हो जनी सर्वचीची नकोरे मना क्रोधहा खेदकारी नकोरे मना कामना नाविकारि न को रे मना लोभः अङ्गीकारना मत्सरुदम्भारु मना, मत्सरु मना श्रेष्ठ धारिष्ट जीवि धरावे मना बोलने जावे स्वये सर्वदा नम्रवाचे वदा वे मना सर्वलोकान्सिरेणीव देहेत्यागिता कीर्तिमागे उरावे मना